श्रीगणेशाय नमः। अस्य श्रीबृहस्पतिस्तोत्रस्य वृत्समदर्षिः अनुष्टुप्छन्दः बृहस्पतिदेवता बृहस्पतिप्रीत्यर्थे जपे विनियोगः। गुरुर्बृहस्पतिर्जीवासुराचारो विदावरन् वागीशो दिशनो दीर्घश्मश्रो पीताम्बरयुवा सदा दृष्टिग्रहादिषु ग्रहपीडापहारकः दयाकरा सौम्यमूर्ति सुरार्चाकङ्गमृति लोकपूजो गुरुर्नितिनो नीतिकारकः तारापतिश्चाङ्गिकसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं श्रुत्वा नामनेतानि या पठेत् आरोग्यबलवान् सेवान् पुत्रवान् सा भवे नरः जीवेदशतं मर्त्यो पापं नश्यति य पूजयेत् गुरुर्दीने पीतगन्धाक्षताम्बरे पुष्पदीपोपहारे च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरु इति श्रीस्कन्दपुराणे बृहस्पतिस्तोत्रं सम्पूर्णम्।